ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಮೈ ಫುಡ್ ಆ್ಯಂಡ್ ಸ್ಪಿರಿಚಿಯಾಲಿಟಿ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಸ್ನೇಹಿತರೆ ಓಂ ಮಹಾಲಕ್ಷ್ಮಿ ಚ ವಿದ್ಮಹೆ ವಿಷ್ಣು ಪತ್ನಿ ಚ ಧೀಮಹೆ ಲಕ್ಷ್ಮಿ ಲಕ್ಷ್ಮೀ ಪ್ರಚೋದಯಾತ್ ಸ್ನೇಹಿತರು ಇವತ್ತು ಧನುರ್ಮಾಸದ ಕೊನೆಯ ಶುಕ್ರವಾರ ಹಾಗಾಗಿ ನಾನು ಧನಲಕ್ಷ್ಮಿ ಸ್ತೋತ್ರವನ್ನು ಹೇಳ್ಕೊಡಕೊಂತೀನಿ ಈ ಸ್ತೋತ್ರವನ್ನು ಧನಧಾನ್ಯ ಸಂಪತ್ತಿಗಾಗಿ ನೀವು ತಪ್ಪದೆ ಹೇಳಿಕೊಂಡು ಆ ಮಹಾಲಕ್ಷ್ಮಿಯ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗ್ರಿ ಬರೀ ಸ್ತೋತ್ರ ಯಾವ ಥರ ಐತೆ ಅಂತ ನೋಡೋಣ ಸ್ನೇಹಿತರೀಗ ಶ್ರೀ ಧನಲಕ್ಷ್ಮಿ ಸ್ತೋತ್ರಂ ಶ್ರೀ ಧನದವ್ವಾ ಚ देवीदेवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं वल्लभ साधूनां। दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायमञ्जसैव धनप्रथं श्रीशिव उवाच पूजयन् पार्वतीवाक्यमिदमाहामहेश्वरः उचितं जगदम्बासी तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्षेऽहं स्तोत्रमुत्तमम् धनदं श्रद्धधानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं, सत्यं सत्यमेव वचो मम पठतः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमयी धनलाभो भवेदाशु नाशमेति दरिद्रता भूभवांश भवां भूतै भक्तिकल्पलतां प्रार्थयेत्थां यथा कामं कामधेनुस्वरूपिणीं धनदे धनदे देवि दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं धरामरे प्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरम् रम्ये रुद्रप्रिये रूपे रामरूपेरतिप्रिये शिखीसकमनोमूर्ते प्रसीदप्रणते मयि आरक्तचरणाम्भोजे सिद्धिसर्वार्थसादायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्थे भगवती मातः कलकण्ठरवामृथे हासावलोकनैर्द्युवे भक्तचिन्तापहारिके रूपलावण्यतारुण्यकारुण्यगुणभाजने वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये प्रयच्छयजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन जगदम्बिके कृपया करुणागारे पार्थि त्वं शुभे वसुधे वसुधारूपे वसुवासववन्दिते। धनदे यजमानाय वरदे वरधा भव ब्रह्मण्यै ब्राह्मण्यै पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रता व्याधीशमनं सुधनप्रधनं श्रीखरे शङ्करे श्रीधे प्रसीदमयि किङ्करे पार्वतीशप्रसादेन सुरेश किङ्करेतं श्रद्धया पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्रुवं धनधाय नमस्तुभ्यं ಪದ್ಮಾಧಿಪಾಯ ಚ ಭವಂತು ಶ್ರೀ ಾಯ ಧನಧಾನಿ ಸಂಪದಕ್ಷ್ಮೀ ಸ್ತೋತ್ರ ಸಂಪೂರ್ಣ ಶ್ರೀಕೃಷ್ಣಾರ್ಪಣದ್ರಲ್ಲ ಸ್ನೇಹಿತರೆ ಶ್ರೀ ಶ್ರೀಧನಲಕ್ಷ್ಮೀ ಸ್ತೋತ್ರ ಯಾವ ಥರ ಇತ್ತಂತ ತಪ್ಪದೇ ನೀವು ಹೇಳಿಕೊಂಡು ಆ ಮಹಾಲಕ್ಷ್ಮಿಯ ಕೃಪೆಗೆ ಪಾತ್ರ ಆಗ್ರಿ ಥ್ಯಾಂಕ್ಸ್ ಫಾರ್ ವಾಚಿಂಗ್ ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಜೈ ಶ್ರೀ ಕೃಷ್ಣ